किरातवाराही स्तोत्रम्। अस्य श्रीकिरातवाराही स्तोत्रमहामन्त्रस्य दूर्वासो भगवान् ऋषिः अनुष्ठुप् छन्दः। श्रीकिरातवाराही मुद्रारूपिणी देवता। हुं बीजं रं शक्तिः क्लीं कीलकं मम सर्वशत्रुक्षयार्थं। श्रीकिरातवाराही स्तोत्रजपे विनियोगः। उग्ररूपं महादेवीं शत्रुनाशनतत्परां क्रूरां किरातवाराहीं वन्देऽहं कार्यसिद्धये। स्वापहीनां मदालस्यामप्रमत्तामतामसीं दंष्ट्राकराळवदनां विकृतास्यां महारवाम् ऊर्ध्वकेशीमुग्रधरां सोमसूर्याग्निलोचनां लोचनाग्निस्फुलिङ्गाब्जैर्भस्मीकृत्वा जगत्त्रयं मोदयन्ती मट्टहासैर्मुहुर्मुहुः। खड्गं च मुसलं चैव पाशं शोणीतपात्रकं दधतीं पञ्चशाक्यै स्वर्णाभरणभूषितां गुञ्जामालां शङ्खमालां नानारत्नविभूषितां वैरिपत्नीकण्ठसूत्राच्छेदनक्षुररूपिणीं क्रोधोद्धतां प्रजाहन्तृ क्षुरीकेवस्थितां सदा जितरम्भोरुयुगळां रिपुसंहारताण्डवीं रुद्रशक्तिं परां व्यक्तामीश्वरीं परदेवतां विभज्य कण्ठदंष्ट्राभ्यां पिबन्तीमसृजं रिपो गोकण्ठमिव शार्दूलो गजकण्ठं यथा हरिः। कपोतायश्च वाराही पतत्यशनया रिपौ सर्वशत्रुञ्च शुष्यन्ति कम्पन्ति सर्वव्याधयः। विधिविष्णुशिवेन्द्राद्या मृत्युभीतिपरायणाः। एवं जगत्त्रयक्षोभकारकक्रोधसंयुतां साधकानां पुरः स्थित्वा प्रवदन्ती मुहुर्मुहुः। प्रचरन्तीं भक्षयामि तपः साधकते रिपून् तेऽपि यानो ब्रह्मजिह्वा शत्रुमारणतत्परां। त्वगसृग्युं समेदोऽस्ति मज्जाशुक्लानि सर्वदा भक्षयन्तीं भक्तशत्रुरचितात् प्राणहारिणीम्। एवं विधां महादेवीं याचेऽहं शत्रुपीडनं शत्रुनाशरूपाणि कर्माणि कुरु पञ्चमी। सर्वशत्रुविनाशार्थं त्वामहं शरणं गतः तस्मादवश्यं शत्रूणां वाराही कुरु नाशनं। पातुमिच्छामि वाराही देवी त्वं रिपुकर्मतः मारयाशु महादेवी तत्कथां तेन कर्मणा। आपदः शत्रुभूताय ग्रहोत्थाराजकाश्चय नानाविधाश्च वाराही स्तम्भयाशु निरन्तरम्। शत्रुग्रामगृहान् देशान् राष्ट्राण्यपि च सर्वदा उच्चाटयाशु वाराही वृकवत्प्रमथाशु तान्। अमुकामुकसंज्ञाश्च शत्रूणां च परस्परं विद्वेषय महादेवी कुर्वन्तं मे प्रयोजनं। यथा नश्यन्ति रिपवस्तथा विद्वेषणं कुरु। यस्मिन् काले रिपुस्तम्भं भक्षणाय समर्पितम् इदानीमेव वाराही भुङ्क्ष्वेदं कालमृत्युवत्। मां दृष्ट्वा ये जनात् नित्यं विद्वेषन्ति हसन्ति च दूषयन्ति च निन्दन्ति वाराह्येतान् प्रमारय। हन्तु ते मुसलं शत्रुन् अशने पतनादिव। शत्रुदेहान् हलं तीक्ष्णं करोतु शकलीकृतान्। हन्तु गात्राणि शत्रूणां दंष्ट्रावाराहि ते शुभे। सिंहदंष्ट्रैपादनखैः
हत्वा शत्रून् सुदुःसहान् पादैर्निपीड्य शत्रूणां गात्राणि महिषो यथा तां स्थाडयन्तीं शृङ्गाभ्यां रिपुं नाशय मेधुना किमुक्तैर्बहुभिर्वाक्यै रचिराच्छत्रुनाशनं कुरु वश्यं कुरु वाराहि भक्तवत्सले एतत् किरातवाराह्यं स्तोत्रमापन्निवारणं मारकं सर्वशत्रूणां सर्वाभीष्टफलप्रदं त्रिसन्ध्यं पठते यस्तु स्तोत्रोक्तफलमश्नुते मुसलेनाथ शत्रूंश्च मारयन्ति स्मरन्ति ये ताक्ष्यारूढां सुवर्णाभां जपेत्तेषां न संशयः अचिराद्दुस्तरं साध्यं हस्तेनाकृष्य दीयते एवं ध्यायेज्जपेद्देवी माकर्षणफलं लभेत् अश्वारूढां रक्तवर्णां रक्तवस्त्राभ्यलङ्कृताम् एवं ध्यायेज्जपेद्देवीं जनवश्यमवाप्नुयात् दंष्ट्राद्धृतभुजां नित्यं प्राणवायुं प्रयच्छति दुर्वास्यां संस्मरेद्देवीं भूलाभं याति बुद्धिमान् सकलेष्टार्थदा देवी साधकस्तत्र दुर्लभः इति श्री किरातवाराही स्तोत्रम्।